ॐ नमो भगवते वासुदेवाय। अतः षष्ठोऽध्यायः। ब्रह्मोवाच वाचां वह्निर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्य अमृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो मोदप्रमोदयोः रूपाणां तेजसां चक्षुः दिवः सूर्यस्य चाक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रम् आकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनम् त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाणि उद्भिज्जजादीनां यैर्वा यज्ञस्तु संवृतः केशश्मश्रुनखान्यस्य शिलालोहाब्रविद्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मणां विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसशिष्ण उपस्तस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निर्वृतेर्मृत्योर्निरयस्य गुतः स्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाड्यो नदीनां तु गोत्राणाम् अस्ति संहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पथम् धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव त इमे मुनयो ग्रजाः सुरासुरनरानागाः कका मृगसरीसृपाः गन्धर्व अप्सरसो यक्षा रक्षो भूतगणो रगाः पशवः पितरा सिद्धा विद्याद्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहऋक्षकेथवस्ताराः तडिदस्तनयिन्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्च यत् तेनेदम् आवृतं विश्वं विदस्तिम् अधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपन् तपति अन्तर्बहिः पुमान् सो अमृतस्य अभयस्येषो मर्त्यमन्नं यदद्यघात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसस्थितिपथो विदुः अमृतं क्षेमम् अभयं
त्रिमूर्ध्नोधायि मूर्धसु पादास्त्रयो बहिश्चासन् अप्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्तु अपरो गृहमेधो अबृहद्व्रतः श्रुतिविचक्रमे विश्वं शासनानशने उभे श्रुतिविचक्रमे विश्वं शासनानशने उभे यद्विद्या च विद्या च पुरुषस्तु उभयाश्रयः यस्माद् अण्डं विराज्जज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यम् अद्यघात् विश्वं गोपी सूर्य इवातपन् यथास्य नाभ्याद् नलिनात् अहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते तेषु यज्ञस्य पशवः स वनस्पतय कुशाः इदं च देवयजनं कालश्च उरुगुणान्वितः वस्तूनि ओषधयः स्नेहा रसलोहमृतो जलम् रुचो यजुंसि सामानि चातुर्होत्रं च सत्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवदानुक्रमकल्पः सङ्कल्पस्तन्त्रमेव च गदयो मदय श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेते संभारा संवृथा मया इति संवृतसंभारः पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैवायजम् ईश्वरम् ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्या क्रतुभिर्विभुं नारायणे भगवति तदितं विश्वम् आहितं गृहीत मायोरुगुणः सर्गादौ अगुणस्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिदृक् इति ते विहितं तात यतेदम् अनुपृच्छसि नान्यद्भगवतः किञ्चित् भाव्यं सद् असदात्मकम् न भारती मेऽङ्ग मृषलोभलक्ष्यते न वै क्वचिन्मे मनसो मृषा गतिः न मे हृषीकाणि पतन्ति असत्पथे यन्मे हृत् औत्कण्ठ्यवधाधृतो हरिः सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनाम् अभिवन्दितः पतिः आस्ताय योगं निपुणं समाहितस्तं नाद्यगच्छं यत आत्मसम्भवः न दोऽस्म्यहं तच्चरणं समीयुषां भवच्चिदं स्वस्त्ययनं सुमङ्गलम् यो ह्यात्ममायाविभवं स्म पर्यगात् यथा नभः स्वान्तम् अथा परे कुतः
नाहं न यूयं यदृथां गतिं विदुः न वामदेव किमुता परे सुराः तन्मायया मोहितबुद्धयस्त्विधं विनिर्मितं चात्मसमं विचक्ष्महे यस्यावतारकर्माणि गायन्ति हि अस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः। स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मनि आत्मना आत्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक् सम्यक् अवस्थितं सत्यं पूर्णम् अनाद्यन्तं निर्गुणं नित्यमद्वयं ऋषे विदन्ति मुनयः प्रशान्तात्म इन्द्रियाशयाः यदा तदेव असत्तर्कैः तिरोधीयेत विप्लुतम् आद्योऽवतारः पुरुषः परस्य कालस्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्तास्नु चरिष्णु भूम्नः अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवधादयश्च स्वर्लोकपाला ककलोकपाला नृलोकपाला स्थललोकपाला गन्धर्वविद्याधरचारणेशा ये रक्षरक्षोरकनागनाथा ये वा ऋषीणां ऋषभापितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्रा अन्ये च ये प्रेतपिशाच भूत कूष्माण्डयाधो मृगपक्षी अधीशा यत्किं च लोके भगवन्महस्वद् ओजस्सहस्वद् फलवत्क्षमावत् श्रीह्रीर्विभूति आत्मवत् अद्भुतार्णं तत्त्वं परं रूपवद् अस्वरूपम् प्राधान्यतो यानृष आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषायशोषान् अनुक्रमिष्येत इमान् सुपेशान्। श्रीहरये नमः। श्रीहरये नमः।